प्यारे विद्यार्थियों, आज हम लोग अपनी पाठ्य पुस्तक के 10वें पाठ जटायोः शौर्यम का उच्चारण इस वीडियो के माध्यम से सीखेंगे। 10वां पाठः जटायोः शौर्यम। प्रस्तुतोऽयं पाठ्यांशः महर्षि वाल्मीकि विरचितं रामायणम् इत्यस्य ग्रन्थस्य अरण्यकाण्डात् समुद्धृतोऽस्ति। अत्र जटायुरावणयोः युद्धस्य वर्णनम् अस्ति। पक्षिराज जटायुः पञ्चवटीकानने विलपन्त्याः सीतायाः करुणक्रन्दनं श्रुत्वा तत्र गच्छति। सः सीतापहरणे निरतं रावणं तस्मात् निन्द्यकर्मणः निवृत्त्यर्थं प्रबोधयति। परञ्च अपरिवर्तितमतिः रावणः तमेव अपसारयति। ततः पक्षिराजः तुण्डेन पादाभ्यां च प्रहरति। स्वनखैः रावणस्य गात्राणि विदारयति। एवञ्च बहुविधा क्रमेण रावणः भग्नधन्वा हतसारथिः हताश्वः व्रणी विरथश्च सञ्जातः। खगाधिपस्य पुनः पुनः अतिशयप्रहारैः व्रणी महाबली रावणः मूर्छितो भवति। स तदा करुणावाचो विलपन्ती सुदुःखिता वनस्पतिगतं गृध्रं ददर्शायतलोचना। स तदा करुणावाचो विलपन्ती सुदुःखिता वनस्पतिगतं गृध्रं ददर्शायतलोचना। जटायो पश्यमार्य ह्रियमाणामनाथवत् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा। जटायो पश्यमार्य ह्रियमाणामनाथवत् अनेन राक्षसेन्द्रेण करुणं पापकर्मणा। तं शब्दमवसुप्तस्तु जटायुरथ शुश्रुवे निरीक्ष्य रावणं क्षिप्रं वैदेहीं च ददर्श सः। तं शब्दमवसुप्तस्तु जटायुरथ शुश्रुवे निरीक्ष्य रावणं क्षिप्रं वैदेहीं च ददर्श सः। ततः पर्वतशृङ्गाभः तीक्ष्णतुण्डः खगोत्तमः वनस्पतिगतः श्रीमान् व्याजहार शुभां गिरम्। ततः पर्वतशृङ्गाभस्तीक्ष्णतुण्डः खगोत्तमः वनस्पतिगतः श्रीमान् व्याजहार शुभां गिरम्। निवर्तय मतिं नीचां परदाराभिमर्शनात् न तत्समाचरेद्धीरो यत्परोऽस्य विगर्हयेत्। निवर्तय मतिं नीचां परदाराभिमर्शनात् न तत्समाचरेद्धीरो यत्परोऽस्य विगर्हयेत्। वृद्धोऽहं त्वमिवाधन्वी सरथः कवचीशरी न चाप्यादाय कुशली वैदेहीं मे गमिष्यसि। वृद्धोऽहं त्वं युवाधन्वी सरथः कवचीशरी न चाप्यादाय कुशली वैदेहीं मे गमिष्यसि। तस्य तीक्ष्णनखाभ्यां तु चरणाभ्यां महाबलः चकार बहुधा गात्रे व्रणान् पतगसत्तमः। तस्य तीक्ष्णनखाभ्यां तु चरणाभ्यां महाबलः चकार बहुधा गात्रे व्रणान् पतगसत्तमः।
ततोस्य सशरं चापं मुक्तामणिविभूषितं चरणाभ्यां महातेजा बभञ्जास्य महद्धनुः। ततोस्य सशरं चापं मुक्तामणिविभूषितं चरणाभ्यां महातेजा बभञ्जास्य महाधनुः। सभग्नधन्वा विरथो हताशो हतसारथिः तलेनाभिजघनाशु जटायुं क्रोधमूर्छितः। सभग्नधन्वा विरथो हताशो हतसारथिः तलेनाभिजघानासु जटायुं क्रोधमूर्छितः। जटायुस्तम् अतिक्रम्य तुण्डेनास्य खगाधिपः वामबाहून् दश तदा व्यपाहरदरिन्दमः। जटायुस्तम् अतिक्रम्य तुण्डेनास्य खगाधिपः वामबाहून् दश तदा व्यपाहरदरिन्दमः। इस प्रकार इस पाठ के उच्चारण को 2-3 बार आप इस वीडियो के माध्यम से सुने और पुस्तक में देख करके उच्चारण करेंगे तो इस पाठ को आपको पढ़ना आ जाएगा। धन्यवाद।